त्रैगुण्याद्भिन्नरूपं भवति हि भुवने हीनमद्योत्तमं यद् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारभेदाः त्वच्क्षेत्रत्वन्निषेवादितु यदिह पुनस्त्वत्परं तत्तु सर्वं प्राहुर्नैगुण्यनिष्ठं तदनुभजनतो मंशुसिद्धौ भवेयं त्वय्येव न्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्तैर्सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान् दस्यौ विप्रे मृगादिष्वपि च सममतिर्मुच्यमानावमानस्पर्धासूयादिदोषः सततमखिल भूतेषु सम्पूजये त्वां त्वद्भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिं कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्मयोऽहं चरेयं त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशस्तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञं तञ्चैनं भक्तियोगं दृढयितुमयि मे साध्यमारोग्यमायुः दिष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजायेव दुग्धं मार्कण्डेयो हि पूर्वं गणकनिगदितद्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वां तव भटनिवहैर्द्रावयामास मृत्युं मार्कण्डेयश्चिरायुः स खलु पुनरपि त्वत्परः पुष्पभद्रातीरे निन्ये तपस्यन्नतुलसुकरतिः षट्सुवन्वन्तराणि देवेन्द्रः सप्तमस्तं सुरयुवति मरुन् मन्मथैर्मोहयिष्यन्ने योगोष्मप्लुष्यमाणैर्न तु पुनर शकत्वज्जनं निर्जयेत्कः प्रीत्या नारायणाख्यस्त्वमत नरसकः प्राप्तवानस्य पार्श्वं तुष्ट्या तोष्टूयमानः स तु विविधवरैर्लोभितो नानुमेने द्रष्टुं मायां त्वदीयां किल पुनरवृणोद्भक्तितृप्तान्तरात्मा माया दुःखानभिज्ञस्तदपि मृगयते नूनमाश्चर्य हेतोः याते त्वय्याशु वाताकुलजलदगलत्तोयपूर्णातिगूर्णत् सप्तार्णो राशिमग्ने जगति सतु जले सम्भ्रमन् वर्षकोटिः दीनः प्रैक्षिष्टदूरे वटदलशयनं कञ्चिदाश्चर्यबालं त्वामेव श्यामलाङ्गं वदन सरसिजन्यस्तपादाङ्गुलीगं दृष्ट्वा त्वां हृष्टरोमा त्वरितमभिगतः स्प्रष्टुकामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलं दृष्टवान् विष्टपौगं भूयोऽपि श्वासवातैर्बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैर्मोदादाश्लेष्टुकामस्त्वयि पिहिततनौ स्वाश्रमे
प्राग्वदासीत् गौर्या सार्धं तदग्रे पुरभिदत गतस्त्वत्प्रियप्रेक्षणार्ति सिद्धानेवास्य दत्त्वा स्वयमयमजरा मृत्युतादीन् गतोऽभूत् एवं त्वत्सेवयैव स्मररि पुररपि स प्रीयते येन तस्मात् मूर्तित्रय्यात्मकस्त्वं ननु सकलनियन्तेति सव्यक्तमासीत् त्र्यंस्मेऽस्मिन् सत्यलोके विधिहरिपुरबिन् मन्दिराण्यूर्ध्वमूर्ध्वं तेभ्योऽप्यूर्ध्वं तु माया विकृतिविरहितो भाति वैकुण्ठलोकः तत्र त्वं कारणाम्बस्यपि पशुपकुले शुद्ध सत्वैकरूपी सच्चित् ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगात् श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोटानिकर भगवती अम्मये शरणं नारायण अखिल गुरोर्भगवन् नमस्ते।